नमः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ ईशावास्यमिदगुं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीतामागृतः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः एवं त्वयि नान्यतेतोऽस्ति न कर्म लिप्यतेरले असुर्यानामते लोका अन्धेन तमसावृताः तागस्ते प्रेत्याभिगच्छन्ति ये के च आत्मानो जनाः अने जदेकं मनसो जवीयो नैरद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतो नान्यत्ते तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्द्विके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहकशोक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमवृणमस्नाभिरगुं शुद्धमपापविद्धम् कविर्मनीषी परिभू स्वयं भूर्यात्यकोऽर्थान्यदाच्छाश्वतेभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमो यौ विद्यायागुम्रताः अन्यदेवाहुर्विद्यया अन्यदाहुरविद्यया इति शुश्रुमधीराणायेन स्तद्विचचक्षिरे विद्यां च विद्यां च यस्तद्वेदो भयगुंसः अविद्यया मृत्युम् दीर्ध्वा विद्यया मृतमश्नुते अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोयौ सम्भूत्यागुम्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणायेन स्तद्विचचक्षिरे सम्भूतिम् च विनाशम् च यस्तद्वेदो भयगुंसः विनाशेन मृत्युम् तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितम् मुखम् तत्त्वम् पोषन्नपावृणसत्यधर्माय दृष्टये पोषन्नेकर्षेयमसूर्यः प्राजापत्यव्योहरश्मीसमोहतेजो यत्ते रूपम् कल्याणतमम् तत्ते पश्यामि योऽसावसो पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदम् भस्मान्तगुं शरीरम् ॐ क्रतोस्मर कृतगस्मर क्रतोस्मर कृतगस्मर
अग्नेरय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमे नो भूयिष्ठां ते नम उक्तिं विधेमाम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः।